सुषमा परमा शोभा सुषमा परमा शोभा शोभा कांतिर्द्युतिच्छविः शोभा कांतिर्द्युतिच्छविः सुषमा परमा शोभा शोभा कांतिर्द्युतिच्छविः सुषमा परमा शोभा शोभा कांतिर्द्युतिच्छविः अवस्यायस्तु निहारस् अवस्यायस्तु निहारस् तुषारस्तु हिनं हिमम् तुषारस्तु हिनं हिमम् अवस्यायस्तु निहारस्तुषारस्तु हिनं हिमम् अवस्यायस्तु निहारस्तु तुषारस्तु हिनं हिमम् प्रालेयं मिहिका चाथ प्रालेयं मिहिका चाथ हिमानी हिमसंहतिः हिमानी हिमसंहतिः प्रालेयं मिहिका चाथ हिमानी हिमसंहतिः प्रालेयं मिहिका चाथ हिमानी हिमसंहतिः शीतं गुणे तद्वदर्थाः सुसीमः शीतं गुणे तद्वदर्थाः शीतं गुणे तद्वदर्थाः सुसीमः शिशिरो जडः सुसीमः शिशिरो जडः शीतं गुणे तद्वदर्थाः शीतं गुणे तद्वदर्थाः सुसीमः शिशिरो जडः सुसीमः शिशिरो जडः शीतं गुणे तद्वदर्थाः सुसीमः शिशिरो जडः शीतं गुणे तद्वदर्थाः सुसीमः शिशिरो जडः सुसीमः शिशिरो जडः सुसीमः शिशिरो जडः शीतं गुणे तद्वदर्थाः सुसीमः शिशिरो जडः शीतं गुणे तद्वदर्थाः सुसीमः शिशिरो जडः तुषारः शीतलः शीतो तुषारः शीतलः शीतो हिमः सप्तान्यलिङ्गकाः हिमः सप्तान्यलिङ्गकाः तुषारः शीतलः शीतो हिमः सप्तान्यलिङ्गकाः तुषारः शीतलः शीतो हिमः सप्तान्यलिङ्गकाः ध्रुव औत्तानपादिः स्यात् ध्रुवौतानपादिः स्यात् दगस्त्यः कुम्भसम्भवः दगस्त्यः कुम्भसम्भवः ध्रुव औत्तानपादिः स्यात् दगस्त्यः कुम्भसम्भवः ध्रुवौतानपादिः स्यात् दगस्त्यः कुम्भसम्भवः मैत्रावरुणिरस्यैव मैत्रावरुणिरस्यैव लोपामुद्रा सधर्मिणी लोपामुद्रा सधर्मिणी मैत्रावरुणिरस्यैव लोपामुद्रा सधर्मिणी मैत्रावरुणिरस्यैव लोपामुद्रा सधर्मिणी नक्षत्रमृच्छम्भं तारा नक्षत्रमिच्छम्भं तारा नक्षत्रमृच्छम्भं तारा नक्षत्रमिच्छम्भं तारा नक्षत्रमृच्छम्भं तारा नक्षत्रमिच्छम्भं तारा तारकाप्युडुवा स्त्रियां तारकाप्युडुवा स्त्रियां नक्षत्रमृच्छम्भं तारा तारकाप्युडुवा स्त्रियां नक्षत्रमिच्छम्भं तारा तारकाप्युडुवा स्त्रियां दाक्षायण्यश्विनीत्यादि दाक्षायण्योऽस्मिनित्यादि ताराश्वयुगस्विनी तारा अश्वयुगस्विनी दाक्षायण्यश्विनीत्यादि तारा अश्वयुगस्विनी दाक्षायण्योऽस्मिनित्यादि तारा अश्वयुगस्विनी दाक्षायण्यश्विनीत्यादि तारा अश्वयुगस्विनी दाक्षायण्योऽस्मिनित्यादि तारा अश्वयुगस्विनी राधा विशाखा पुष्ये राधा विशाखा पुष्ये राधा विशाखा पुष्येतु राधा विशाखा पुष्येतु राधा विशाखा पुष्येतु राधा विशाखा पुष्येतु सिद्ध्यतिस्यौ स्रविष्ठया सिद्ध्यतिस्यौ स्रविष्ठया राधा विशाखा पुष्येतु सिद्ध्यतिस्यौ स्रविष्ठया राधा विशाखा पुष्येतु सिद्ध्यतिस्यौ स्रविष्ठया समाधनिष्ठाः स्युः प्रोष्ठ समाधनिष्ठा स्युः प्रोष्ठ पदा भाद्रपदाः स्त्रियः पदा भाद्रपदा स्त्रियः समाधनिष्ठाः स्युः प्रोष्ठ पदा भाद्रपदाः स्त्रियः समाधनिष्ठा स्युः प्रोष्ठ पदा भाद्रपदा स्त्रियः मृगशीर्षमृगशिरस् मृगशीर्षमृगशिरस् तस्मिन्नेवाग्रहायणी तस्मिन्नेवाग्रहायणी मृगशीर्षमृगशिरस् मृगशीर्षमृगशिरस् तस्मिन्नेवाग्रहायणी तस्मिन्नेवाग्रहायणी मृगशीर्षमृगशिरस् तस्मिन्नेवाग्रहायणी मृगशीर्षमृगशिरस् तस्मिन्नेवाग्रहायणी
इल्वलास्तच्छिरो देशे इल्वलास्तच्छिरो देशे तारका निवसन्ति याः तारका निवसन्ति याः इल्वलास्तच्छिरो देशे तारका निवसन्ति याः इल्वलास्तच्छिरो देशे तारका निवसन्ति याः बृहस्पतिः सुराचार्यो बृहस्पतिः सुराचार्यो गीष्पतिर्धिषणो गुरुः गीष्पतिर्धिषणो गुरुः गीष्पतिर्धिषणो गुरुः गीष्पतिर्धिषणो गुरुः बृहस्पतिः सुराचार्यो गीष्पतिर्धिषणो गुरुः बृहस्पतिः सुराचार्यो गीष्पतिर्धिषणो गुरुः जीव आंगिरसो वाचस् जीवांगिरसो वाचस् पतिश्चित्रशिखण्डिजः पतिश्चित्रशिखण्डिजः जीव आंगिरसो वाचस् पतिश्चित्रशिखण्डिजः जीवांगिरसो वाचस् पतिश्चित्रशिखण्डिजः। ये वाचस्पति है, तो वाचस को हम अलग बताए दे रहे हैं पढ़ने बस के लिए, बाकी उसको उच्चारण करने के लिए वास्तव में क्या है, वाचस्पति है, वाचस्पति ही चित्रशिखण्डिजः है, इस तरह से इसको समझना चाहिए। जीव ये सब गुरु के नाम है, क्या है। अब देखो शुक्राचार्य के आगे नाम आ रहे हैं। शुक्रो दैत्य गुरु काव्य शुक्रो दैत्य गुरु काव्य शुक्रो दैत्य गुरु काव्य शुक्रो दैत्य गुरु काव्य उशना भार्गवः कविः उशना भार्गवः कविः शुक्रो दैत्य गुरु काव्य उशना भार्गवः कविः शुक्रो दैत्य गुरु काव्य शुक्रो दैत्य गुरु काव्य उशना भार्गवः कविः शुक्रो दैत्य गुरु काव्य उशना भार्गवः कविः शुक्रो दैत्य गुरु काव्य उशना भार्गवः कविः अंगारकः कुजो भौमो अंगारकः कुजो भौमो लोहितांगो महीसुतः लोहितांगो महीसुतः अंगारकः कुजो भौमो लोहितांगो महीसुतः अंगारकः कुजो भौमो लोहितांगो महीसुतः लोहितांगो महीसुतः लोहितांगो महीसुतः अंगारकः कुजो भौमो लोहितांगो महीसुतः अंगारकः कुजो भौमो लोहितांगो महीसुतः रौहिणेयो बुधा सौम्यः रौहिणेयो बुधा सौम्यः समौ सौरिशनैश्चरौ समौ सौरिशनैश्चरौ समौ सौरिशनैश्चरौ समौ सौरिशनैश्चरौ रौहिणेयो बुधा सौम्यः समौ सौरिशनैश्चरौ रौहिणेयो बुधा सौम्यः समौ सौरिशनैश्चरौ तमस्तु राहुः स्वर्भानुः तमस्तु राहुः स्वर्भानुः संहिकेयो विधुन्तुदः संहिकेयो विधुन्तुदः संहिकेयो विधुन्तुदः संहिकेयो विधुन्तुदः तमस्तु राहुः स्वर्भानुः संहिकेयो विधुन्तुदः तमस्तु राहुः स्वर्भानुः संहिकेयो विधुन्तुदः स्वर्भानुः स्वर्भानुः संहिकेयो विधुन्तुदः संहिकेयो विधुन्तुदः तमस्तु राहुः स्वर्भानुः संहिकेयो विधुन्तुदः तमस्तु राहुः स्वर्भानुः संहिकेयो विधुन्तुदः सप्तर्षयो मरीच्यत्रि सप्तर्षयो मरीच्यत्रि सप्तर्षयो मरीच्यत्रि सप्तर्षयो मरीच्यत्रि मुखाश्चित्रशिखण्डिनः मुखाश्चित्रशिखण्डिनः। यहाँ मरीचि है और अत्रि है, मरीचि अत्रि यण हो गया तो क्या बन गया, मरीच्यत्रि। इस तरह से इसको समझ लेना है। तो सप्तर्षयो मरीच्यत्रि मुखाश्चित्रशिखण्डिनः सप्तर्षयो मरीच्यत्रि मुखाश्चित्रशिखण्डिनः राशीनामुदयो लग्नं राशीनामुदयो लग्नं ते तु मे सवृषादयः ते तु मे सवृषादयः राशीनामुदयो लग्नं ते तु मे सवृषादयः राशीनामुदयो लग्नं ते तु मे सवृषादयः सूर्यार्यमादित्य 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 द्वादशात्मदिवाकराः द्वादशात्मदिवाकराः
सूर्यार्यमादित्य द्वादशात्मदिवाकराः सूर्यार्यमादित्य द्वादशात्मदिवाकराः भास्कराहस्करब्रघ्न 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 प्रभाकरविभाकराः प्रभाकरविभाकराः भास्कराहस्करब्रघ्न प्रभाकरविभाकराः भास्कराहस्करब्रघ्न प्रभाकरविभाकराः भास्वद्विवस्वत्सप्तास्व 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 हरिदस्सोष्णरश्मयः हरिदस्रोष्णरश्मयः हरिदस्सोष्णरश्मयः हरिदस्रोष्णरश्मयः हरित अश्व उष्ण रश्मयः ऐसा है। तो हरिदस्व उष्ण रश्मयः आ में और ऊ में गुण हो गया तो क्या बने हरिदस्रोष्ण रश्मयः हरिदस्सोष्ण रश्मयः। तो भास्वद्विवस्वत्सप्तास्व हरिदस् हाँ बोलो भास्वद्विवस्वत्सप्तास्व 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 हरिदस्सोष्णरश्मयः हरिदस्रोष्णरश्मयः भास्वद्विवस्वत्सप्तास्व हरिदस्सोष्णरश्मयः भास्वद्विवस्वत्सप्तास्व हरिदस्रोष्णरश्मयः विकर्तनार्कमार्तण्ड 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 मिहिरारुणपूषणः मिहिरारुणपूषणः विकर्तनार्कमार्तण्ड मिहिरारुणपूषणः विकर्तनार्कमार्तण्ड मिहिरारुणपूषणः विकर्तनार्कमार्तण्ड मिहिरारुणपूषणः विकर्तनार्कमार्तण्ड मिहिरारुणपूषणः द्युमणिस्तरणिर्मित्रस् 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 चित्रभानुर्विरोचनः चित्रभानुर्विरोचनः द्युमणिस्तरणिर्मित्रस् चित्रभानुर्विरोचनः द्युमणिस्तरणिर्मित्रस् चित्रभानुर्विरोचनः विभावसुर्ग्रहपतिस् विभावसुरग्रहपतिस् विभावसुर्ग्रहपतिस् विभावसुरग्रहपतिस् त्विषां पतिरहर्पतिः त्विषां पतिरहर्पतिः त्विषां पतिरहर्पतिः त्विषां पतिरहर्पतिः विभावसुर्ग्रहपतिस्त्विषां पतिरहर्पतिः विभावसुरग्रहपतिस् त्विषां पतिरहर्पतिः भानुर्हंसः सहस्रांशुस् भानुर्हंसः सहस्रांशुस् तपनः सविता रविः तपनः सविता रविः भानुर्हंसः सहस्रांशुस् भानुर्हंसः सहस्रांशुस् भानुर्हंसः सहस्रांशुस् तपनः सविता रविः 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 पद्माक्षस्तेजसां राशिस् पद्माक्षस्तेजसां राशिस् पद्माक्षस्तेजसां राशिस् पद्माक्षस्तेजसां राशिस् छायानाथस्तमिस्रः छायानाथस्तमिस्रः पद्माक्षस्तेजसां राशिस् छायानाथस्तमिस्रः पद्माक्षस्तेजसां राशिस् छायानाथस्तमिस्रः कर्मसाक्षी जगच्चक्षुर् कर्मसाक्षी जगच्चक्षुर् लोकबन्धुस्त्रयीतनुः लोकबन्धुस्त्रयीतनुः कर्मसाक्षी जगच्चक्षुर्लोकबन्धुस्त्रयीतनुः कर्मसाक्षी जगच्चक्षुर्लोकबन्धुस्त्रयीतनुः प्रद्योतनो दिनमणिः प्रद्योतनो दिनमणिः प्रद्योतनो दिनमणिः प्रद्योतनो दिनमणिः खद्योतो लोकबान्धवः खद्योतो लोकबान्धवः प्रद्योतनो दिनमणिः खद्योतो लोकबान्धवः प्रद्योतनो दिनमणिः खद्योतो लोकबान्धवः इनो भगो धाम निधिस् इनो भगो धाम निधिस् इनो भगो धाम निधिस् इनो भगो धाम निधिस्
चांसुमाल्यब्जिनीपतिः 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 इनो भगो धाम निधिश्चांसुमाल्यब्जिनीपतिः इनो भगो धाम निधिश्चांसुमाल्यब्जिनीपतिः माठरः पिङ्गलो दण्डस् मातरः पिङ्गलो दण्डस् चण्डांसोः पारिपार्श्विकाः चण्डांसोः पारिपार्श्विकाः माठरः पिङ्गलो दण्डस् चण्डांसोः पारिपार्श्विकाः मातरः पिङ्गलो दण्डस् चण्डांसोः पारिपार्श्विकाः सूरसूतोऽरुणो नूरुः सूरसूतोरुणो नूरुः सूरसूतोऽरुणो नूरुः सूरसूतोरुणो नूरुः काश्यपिर्गरुणाग्रजः काश्यपिर्गरुणाग्रजः सूरसूतोऽरुणो नूरुः काश्यपिर्गरुणाग्रजः सूरसूतोरुणो नूरुः काश्यपिर्गरुणाग्रजः परिवेशस्तु परिधि परिवेशस्तु परिधि परिवेशस्तु परिधि परिवेशस्तु परिधि रूपसूर्यकमण्डले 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 परिवेशस्तु परिधि रूपसूर्यकमण्डले परिवेशस्तु परिधि रूपसूर्यकमण्डले किरणोस्रमयूखांसु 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 गभस्ति घृणिरस्मयः गभस्ति घृणिरस्मयः गभस्ति घृणिरस्मयः गभस्ति घृणिरस्मयः किरणोस्रमयूखांसु गभस्ति घृणिरस्मयः किरणोस्रमयूखांसु गभस्ति घृणिरस्मयः भानुः करो मरीचिस्त्री भानुः करो मरीचिः स्त्री भानुः करो मरीचिः स्त्री भानुः करो मरीचिः स्त्री पुंसयोर्दीधितिः स्त्रियाम् पुंसयोर्दीधितिः स्त्रियाम् पुंसयोर्दीधितिः स्त्रियाम् पुंसयोर्दीधितिः स्त्रियाम् भानुः करो मरीचिः स्त्री पुंसयोर्दीधितिः स्त्रियाम् भानुः करो मरीचिः स्त्री पुंसयोर्दीधितिः स्त्रियाम् स्युः प्रभारुग्रचिस्त्विड् सुप्रभारुग्रुचिस्त्विड् स्युः प्रभारुग्रचिस्त्विड् सुप्रभारुग्रुचिस्त्विड् भाभाश्छविद्युतिदीप्तयः भाभाश्छविद्युतिदीप्तयः स्युः प्रभारुग्रचिस्त्विड् भाभाश्छविद्युतिदीप्तयः सुप्रभारुग्रुचिस्त्विड् भाभाश्छविद्युतिदीप्तयः स्युः प्रभारुग्रचिस्त्विड् भाभाश्छविद्युतिदीप्तयः सुप्रभारुग्रुचिस्त्विड् भाभाश्छविद्युतिदीप्तयः रोचिः सोचिरुभे क्लीबे रोचिः सोचिरुभे क्लीबे प्रकाशोद्योत आतपः प्रकाशो द्योत आतपः कोष्णं कवोष्णं मन्दोष्णं कोष्णं कवोष्णं मन्दोष्णं कदुष्णं त्रिषु तद्वति कदुष्णं त्रिषु तद्वति कोष्णं कवोष्णं मन्दोष्णं कदुष्णं त्रिषु तद्वति कोष्णं कवोष्णं मन्दोष्णं कदुष्णं त्रिषु तद्वति तिग्मं तीक्ष्णं खरं तद्वन् तिग्मं तीक्ष्णं खरं तद्वन् तिग्मं तीक्ष्णं खरं तद्वन् तिग्मं तीक्ष्णं खरं तद्वन् संयोग परे है ना, इसलिए ती क्या हो जाएगा, गुरु हो जाएगा। संयोगे परे गुरु भवति, है कि नहीं। तो संयोगो गुरु, संयोगे गुरु सूत्र है, संयोगे गुरु, उससे क्या हो जाता है, ती गुरु हो जाएगा। इसलिए तिग्मं तीक्ष्णं खरं तद्वन् तिग्मं तीक्ष्णं खरं तद्वन् मृगतृष्णा मरीचिका मृगतृष्णा मरीचिका मृगतृष्णा मरीचिका मृगतृष्णा मरीचिका तिग्मं तीक्ष्णं खरं तद्वन् मृगतृष्णा मरीचिका तिग्मं तीक्ष्णं खरं तद्वन् मृगतृष्णा मरीचिका इति दिग्वर्गः इति दिग्वर्गः अथ कालवर्गः अथ कालवर्गः कालोदिष्टोप्यनेहापि कालोदिष्टोप्यनेहापि समयोप्यथ पक्षतिः समयोप्यथ पक्षतिः कालोदिष्टोप्यनेहापि समयोप्यथ पक्षतिः कालोदिष्टोप्यनेहापि समयोप्यथ पक्षतिः प्रतिपद्वे इमे स्त्रीत्वे प्रतिपद्वे इमे स्त्रीत्वे प्रतिपद्वे इमे स्त्रीत्वे प्रतिपद्वे इमे स्त्रीत्वे तदाद्यास्तिथयोदयोः तदाद्यास्तिथयोद्वयोः
तदाद्यास्तिथयोदयोः तदाद्यास्तिथयोदयोः प्रतिपद्वे इमे स्त्रीत्वे तदाद्यास्तिथयोदयोः प्रतिपद्ये इमे स्त्रीत्वे तदाद्यास्तिथयोदयोः घस्रोदिनाहनिवातु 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 क्लीवे दिवसवासरौ क्लीवे दिवसवासरौ घस्रोदिनाहनिवातु क्लीवे दिवसवासरौ घस्रोदिनाहनिवातु क्लीवे दिवसवासरौ प्रत्यूषो अहर्मुखं कल्य प्रत्यूषो हनुकं कल्य मुसः प्रत्यूषसि अपि मुसः प्रत्यूषसि अपि प्रत्यूषो हर्मुखं कल्य प्रत्यूषो हनुकं कल्य मुसः प्रत्यूषसि अपि मुसः प्रत्यूषसि अपि प्रत्यूषो हर्मुखं कल्य मुसः प्रत्यूषसि अपि प्रत्यूषो हर्मुकं कल्य मुसः प्रत्यूषसि अपि व्युष्टं विभातं द्वे क्लीवे व्युष्टं विभातं द्वे क्लीवे व्युष्टं विभातं द्वे क्लीवे व्युष्टं विभातं द्वे क्लीवे व्युष्टम है व्युष्टम तो व्युष्टम विभातं द्वे क्लीवे व्युष्टं विभातं द्वे क्लीवे व्युष्टम विभातं द्वे क्लीवे व्युष्टं विभातं द्वे क्लीवे पुंसि गोसर्ग इष्यते पुंसि गोसर्ग इष्यते व्युष्टम विभातं द्वे क्लीवे पुंसि गोसर्ग इष्यते व्युष्टं विभातं द्वे क्लीवे पुंसि गोसर्ग इष्यते प्रभातञ्च दिनान्ते तु प्रभातं च दिनान्ते तु सायं संध्या पितृप्रसूः सायं संध्या पितृप्रसूः प्रभातञ्च दिनान्ते तु सायं संध्या पितृप्रसूः प्रभातं च दिनान्ते तु सायं संध्या पितृप्रसूः प्राणापराह्नमध्याह्नास् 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 प्राण अपराह्न और मध्याह्न तीन होते हैं ना काल प्राण अपराह्न और मध्याह्न तो प्राण सुबह वाला है अपराह्न शाम वाला है और मध्याह्न क्या है दोपहर वाला है समझे कि नहीं तो प्राणापराह्न मध्याह्नास् प्राणापराह्नमध्याह्नास् त्रिसन्ध्यमथ सर्वरी त्रिसन्ध्यमथ सर्वरी त्रिसन्ध्यमथ सर्वरी त्रिसन्ध्यमथ सर्वरी प्राणापराह्न मध्याह्नास् त्रिसन्ध्यमथ सर्वरी प्राणापराह्नमध्याह्नास् त्रिसन्ध्यमथ सर्वरी निशा निशीथिनी रात्रिस् निशा निशीथिनी रात्रिस् निशा निशीथिनी रात्रिस् निशा निशीथिनी रात्रिस् त्रियामाक्षणदा छपा त्रियामाक्षणदा छपा निशा निशीथिनी रात्रिस्त्रियामाक्षणदा छपा निशा निशीथिनी रात्रिस्त्रियामाक्षणदा छपा विभावरी तमस्विन्यौ विभावरी तमस्मिन्यौ विभावरी तमस्विन्यौ विभावरी तमस्मिन्यौ रजनीयामिनी तमी रजनीयामिनी तमी विभावरी तमस्विन्यौ रजनीयामिनी तमी विभावरी तमस्मिन्यौ रजनीयामिनी तमी तमिस्रा तामसी रात्रिर् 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 ज्योत्स्नी चंद्रिकयान्विता ज्योत्स्नी चंद्रिकायान्विता तमिस्रा तामसी रात्रिर् ज्योत्स्नी चंद्रिकयान्विता तमिस्रा तामसी रात्रिर् ज्योत्स्नी चंद्रिकायान्विता आगामि वर्तमानाहर आगामि वर्तमानाहर आगामि वर्तमानाहर आगामि वर्तमानाहर युक्तायां दिशि पक्षिणी युक्तायां निशि पक्षिणी युक्तायां निशि पक्षिणी युक्तायां निशि पक्षिणी आगामि वर्तमानाहर युक्तायां निशि पक्षिणी आगामि वर्तमानाहर युक्तायां निशि पक्षिणी गणरात्रं निशावह्भ्यः गणरात्रं निशावह्भ्यः प्रदोषो रजनीमुखं प्रदोषो रजनीमुखं गणरात्रं निशावह्भ्यः
गणरात्रं निशा बह्व्यः गणरात्रं निशा बह्व्यः प्रदोषो रजनीमुखम् गणरात्रं निशा बह्व्यः प्रदोषो रजनीमुखम् अर्धरात्रनिशीथौ द्वौ अर्धरात्रनिशीथौ द्वौ अर्धरात्रनिशीथौ द्वौ अर्धरात्रनिशीथौ द्वौ द्वौ याम प्रहरौ समौ द्वौ यामप्रहरौ समौ द्वौ याम प्रहरौ समौ द्वौ यामप्रहरौ समौ द्वौ याम प्रहरौ समौ द्वौ यामप्रहरौ समौ अर्धरात्रनिशीथौ द्वौ द्वौ याम प्रहरौ समौ अर्धरात्रनिशीथौ द्वौ द्वौ यामप्रहरौ समौ अर्धरात्रनिशीथौ द्वौ द्वौ याम प्रहरौ समौ अर्धरात्रनिशीथौ द्वौ द्वौ यामप्रहरौ समौ सपर्वसन्धि प्रतिपत् सपर्वसन्धि प्रतिपत् पंचदस्योर्यदन्तरम् पञ्चदस्योर्यदन्तरम् सपर्वसन्धि प्रतिपत् सपर्वसन्धि प्रतिपत् सपर्वसन्धि प्रतिपत् पंचदस्योर्यदन्तरम् सपर्वसन्धि प्रतिपत् पञ्चदस्योर्यदन्तरम् सपर्वसन्धि प्रतिपत् पंचदस्योर्यदन्तरम् सपर्वसन्धि प्रतिपत् पञ्चदस्योर्यदन्तरम् पक्षान्तौ पंचदस्यौ द्वे पक्षान्तौ पञ्चदस्यौ द्वे पौर्णमासी तु पूर्णिमा पौर्णमासी तु पूर्णिमा पौर्णमासी तु पूर्णिमा पौर्णमासी तु पूर्णिमा पक्षान्तौ पंचदस्यौ द्वे पक्षान्तौ पञ्चदस्यौ द्वे पौर्णमासी तु पूर्णिमा पौर्णमासी तु पूर्णिमा कलाहीने सानुमतिः कलाहीने सानुमतिः पूर्णेराकानि साकरे पूर्णेराकानि साकरे कलाहीने सानुमतिः पूर्णेराकानि साकरे कलाहीने सानुमतिः पूर्णेराकानि साकरे अमावास्या त्वमावस्या अमावास्या त्वमावस्या अमावास्या त्वमावस्या अमावास्या त्वमावस्या दरसः सूर्येन्दुसङ्गमः दरसः सूर्येन्दुसङ्गमः अमावास्या त्वमावस्या दरसः सूर्येन्दुसङ्गमः अमावास्या त्वमावस्या दरसः सूर्येन्दुसङ्गमः अमावास्या त्वमावस्या दरसः सूर्येन्दुसङ्गमः अमावास्या त्वमावस्या दरसः सूर्येन्दुसङ्गमः सा दृष्टेन्दुः सिनीवाली सा दृष्टेन्दुः सिनीवाली सा दृष्टेन्दुः सिनीवाली सा दृष्टेन्दुः सिनीवाली सा नष्टेन्दुकलाकुहुः सा नष्टेन्दुकलाकुहुः सा दृष्टेन्दुः सिनीवाली सा नष्टेन्दुकलाकुहुः सा दृष्टेन्दुः सिनीवाली सा नष्टेन्दुकलाकुहुः उपरागो ग्रहो राहु उपरागो ग्रहो राहु उपरागो ग्रहो राहु उपरागो ग्रहो राहु ग्रस्ते त्विन्दौ च पूष्णि च ग्रस्ते त्विन्दौ च पूष्णि च उपरागो ग्रहो राहु ग्रस्ते त्विन्दौ च पूष्णि च उपरागो ग्रहो राहु ग्रस्ते त्विन्दौ च पूष्णि च सोपप्लवोपरक्तौ द्वा सोपप्लवोपरक्तौ द्वा सोपप्लवोपरक्तौ द्वा सोपप्लवोपरक्तौ द्वा वग्नुत्पात उपाहितः वग्न्युत्पात उपाहितः वग्नुत्पात उपाहितः वग्न्युत्पात उपाहितः सोपप्लवोपरक्तौ द्वा वग्नुत्पात उपाहितः सोपप्लवोपरक्तौ द्वा वग्न्युत्पात उपाहितः एकयोक्त्या पुष्पवन्तौ एकयोक्त्या पुष्पवन्तौ एकयोक्त्या पुष्पवन्तौ एकयोक्त्या पुष्पवन्तौ दिवाकरनिशाकरौ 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 एकयोक्त्या पुष्पवन्तौ दिवाकरनिशाकरौ एकयोक्त्या पुष्पवन्तौ दिवाकरनिशाकरौ 18 निमेषास्तु काष्ठा 30 ताः कला 18 निमेषास्तु काष्ठा 30 ताः कला
अष्टादश निमेषास्तु काष्ठात्रिंशत्तु ताः कला अष्टादश निमेषास्तु काष्ठात्रिंशत्तु ताः कला काष्ठात्रिंशत्तु ताः कला काष्ठात्रिंशत्तु ताः कला तास्तु त्रिंशत्क्षणस्ते तु तास्तु त्रिंशत्क्षणस्ते तु मुहूर्तो द्वादशास्त्रियां मुहूर्तो द्वादशास्त्रियाम् तास्तु त्रिंशत्क्षणस्ते तु तास्तु त्रिंशत्क्षणस्ते तु मुहूर्तो द्वादशास्त्रियां मुहूर्तो द्वादशास्त्रियाम् तास्तु त्रिंशत्क्षणस्ते तु मुहूर्तो द्वादशास्त्रियां तास्तु त्रिंशत्क्षणस्ते तु मुहूर्तो द्वादशास्त्रियाम् ते तु त्रिंशदहोरात्रः ते तु त्रिंशदहोरात्रः पक्षस्ते दशपञ्च च पक्षस्ते दशपञ्च च ते तु त्रिंशदहोरात्रः पक्षस्ते दशपञ्च च ते तु त्रिंशदहोरात्रः पक्षस्ते दशपञ्च च पक्षौ पूर्वापरौ शुक्ल पक्षौ पूर्वापरौ शुक्ल कृष्णौ मासस्तु तावुभौ कृष्णौ मासस्तु तावुभौ पक्षौ पूर्वापरौ शुक्ल पक्षौ पूर्वापरौ शुक्ल कृष्णौ मासस्तु तावुभौ कृष्णौ मासस्तु तावुभौ पक्षौ पूर्वापरौ शुक्ल कृष्णौ मासस्तु तावुभौ पक्षौ पूर्वापरौ शुक्ल कृष्णौ मासस्तु तावुभौ द्वौ द्वौ मार्गादिमासौ स्यात् द्वौ मार्गादिमासौ स्यात् द्वौ द्वौ मार्गादिमासौ स्यात् द्वौ मार्गादिमासौ स्यात् धृतुस्तैरयनं त्रिभिः ऋतुस्तैरयनं त्रिभिः धृतुस्तैरयनं त्रिभिः ऋतुस्तैरयनं त्रिभिः धृतुस्तैरयनं त्रिभिः ऋतुस्तैरयनं त्रिभिः अयने द्वौ द्वौ मार्गादिमासौ स्यात् द्वौ मार्गादिमासौ स्यात् धृतुस्तैरयनं त्रिभिः ऋतुस्तैरयनं त्रिभिः द्वौ द्वौ मार्गादिमासौ स्यात् धृतुस्तैरयनं त्रिभिः द्वौ मार्गादिमासौ स्यात् ऋतुस्तैरयनं त्रिभिः अयने द्वे गतिरुदक् अयने द्वे गतिरुदक् अयने द्वे गतिरुदक् अयने द्वे गतिरुदक् दक्षिणार्कस्य वत्सरः दक्षिणार्कस्य वत्सरः अयने द्वे गतिरुदक् दक्षिणार्कस्य वत्सरः अयने द्वे गतिरुदक् दक्षिणार्कस्य वत्सरः समरात्रिन्दिवे काले समरात्रिन्दिवे काले विसुवद्विसुवं च तत् विसुवद्विसुवं च तत् समरात्रिन्दिवे काले समरात्रिन्दिवे काले विसुवद्विसुवं च तत् विसुवद्विसुवं च तत् पुष्ययुक्ता पौर्णमासी पुष्पयुक्ता पौर्णमासी पुष्ययुक्ता पौर्णमासी पुष्पयुक्ता पौर्णमासी पौषी मासे तु यत्र सा पौषी मासे तु यत्र सा पुष्ययुक्ता पौर्णमासी पुष्ययुक्ता पौर्णमासी पौषी मासे तु यत्र सा पौषी मासे तु यत्र सा पुष्ययुक्ता पौर्णमासी पौषी मासे तु यत्र सा पुष्ययुक्ता पौर्णमासी पौषी मासे तु यत्र सा नाम्ना सा पौषो माघा नाम्ना सा पौषो माघा नाम्ना सा पौषो माघा नाम्ना सा पौषो माघा द्याश्चैवमेकादशा परे द्याश्चैवमेकादशा परे द्याश्चैवमेकादशा परे द्याश्चैवमेकादशा परे मार्गशीर्षे सह मार्ग मार्गशीर्षे सह मार्ग मार्गशीर्षे सह मार्ग मार्गशीर्षे सह मार्ग आग्रहायणिकश्च सः आग्रहायणिकश्च सः आग्रहायणिकश्च सः आग्रहायणिकश्च सः मार्गशीर्षे सह मार्ग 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 आग्रहायणिकश्च सः पौषे तैस्सहस्यौ द्वौ पौषे तैस्सहस्यौ द्वौ
तपामाघेथ फाल्गुने तपामाघेत फाल्गुने पौषे तैषसहस्यौ द्वौ पौषे तैषसहस्यौ द्वौ तपामाघेथ फाल्गुने तपामाघेत फाल्गुने पौषे तैषसहस्यौ द्वौ तपामाघेथ फाल्गुने पौषे तैषसहस्यौ द्वौ तपामाघेत फाल्गुने पौषे तैषसहस्यौ द्वौ तपामाघेथ फाल्गुने पौषे तैषसहस्यौ द्वौ तपामाघेत फाल्गुने स्यात्तपस्यः फाल्गुनिकः स्यात् तपस्यः फाल्गुनिकः स्यात् तपस्यः फाल्गुनिकः स्यात् तपस्यः फाल्गुनिकः स्याच्चैत्रे चैत्रिको मधुः स्यात् चैत्रे चैत्रिको मधुः स्यात् तपस्यः फाल्गुनिकः स्यात् तपस्यः फाल्गुनिकः स्याच्चैत्रे चैत्रिको मधुः स्यात् चैत्रे चैत्रिको मधुः स्यात् तपस्यः फाल्गुनिकः स्याच्चैत्रे चैत्रिको मधुः स्यात् तपस्यः फाल्गुनिकः स्यात् चैत्रे चैत्रिको मधुः वैशाखे माधवो राधो वैशाखे माधवो राधो ज्येष्ठे शुक्रः शुचिस्त्वयम् ज्येष्ठे शुक्रः शुचिस्त्वयम् वैशाखे माधवो राधो वैशाखे माधवो राधो ज्येष्ठे शुक्रः शुचिस्त्वयम् ज्येष्ठे शुक्रः शुचिस्त्वयम् वैशाखे माधवो राधो ज्येष्ठे शुक्रः शुचिस्त्वयम् वैशाखे माधवो राधो ज्येष्ठे शुक्रः शुचिस्त्वयम् आषाढ़े श्रावणे तु स्यान् आषाढे श्रावणे तु स्यान् आषाढ़े श्रावणे तु स्यान् आषाढे श्रावणे तु स्यान् नभाः श्रावणिकश्च सः नभाः श्रावणिकश्च सः नभाः श्रावणिकश्च सः नभाः श्रावणिकश्च सः आषाढ़े श्रावणे तु स्यान्नभाः श्रावणिकश्च सः आषाढे श्रावणे तु स्यान् नभाः श्रावणिकश्च सः स्युर्नभस्य प्रौष्ठपद स्यूनभस्य प्रौष्ठपद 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 भाद्रभाद्रपदाः समाः भाद्रभाद्रपदाः समाः स्युर्नभस्य प्रौष्ठपद भाद्रभाद्रपदाः समाः स्यूनभस्य प्रौष्ठपद भाद्रभाद्रपदाः समाः स्यादाश्विनी सोप्यास्व स्यादाश्विनी सोप्यास्व स्यादाश्विनी सोप्यास्व स्यादाश्विनी सोप्यास्व युजोऽपि स्यात्तु कार्तिके युजोऽपि स्यात्तु कार्तिके युजोऽपि स्यात्तु कार्तिके युजोऽपि स्यात्तु कार्तिके स्यादाश्विनी सोप्यास्व युजोऽपि स्यात्तु कार्तिके स्यादाश्विनी सोप्यास्व युजोऽपि स्यात्तु कार्तिके बाहुलोर्जौ कार्तिकिको बाहुलोर्जौ कार्तिकिको बाहुलोर्जौ कार्तिकिको बाहुलोर्जौ कार्तिकिको हेमन्तः शिशिरोस्त्रियाम् हेमन्तः शिशिरोस्त्रियाम् हेमन्तः शिशिरोस्त्रियाम् हेमन्तः शिशिरोस्त्रियाम् बाहुलोर्जौ कार्तिकिको हेमन्तः शिशिरोस्त्रियाम् बाहुलोर्जौ कार्तिकिको हेमन्तः शिशिरोस्त्रियाम् बाहुलोर्जौ कार्तिकिको हेमन्तः शिशिरोस्त्रियाम् बाहुलोर्जौ कार्तिकिको हेमन्तः शिशिरोस्त्रियाम् वसन्ते पुष्पसमयः वसन्ते पुष्पसमयः वसन्ते पुष्पसमयः वसन्ते पुष्पसमयः सुरभिर्ग्रीष्म ऊष्मकः सुरभिर्ग्रीष्म ऊष्मकः सुरभिर्ग्रीष्म ऊष्मकः सुरभिर्ग्रीष्म ऊष्मकः वसन्ते पुष्पसमयः सुरभिर्ग्रीष्म ऊष्मकः वसन्ते पुष्पसमयः सुरभिर्ग्रीष्म ऊष्मकः निदाघ उष्णोपगम निदाघ उष्णोपगम निदाघ उष्णोपगम निदाघ उष्णोपगम उष्ण ऊष्मागमस्तपः उष्ण ऊष्मागमस्तपः निदाघ उष्णोपगम निदाघ उष्णोपगम
उष्ण ऊष्मागमस्तपः उष्ण ऊष्मागमस्तपः निदाघ उष्णोपगम उष्ण ऊष्मागमस्तपः निदाग उष्णोपगम उष्ण ऊष्मागमस्तपः स्त्रियां प्रावृट् स्त्रियां भूम्नि स्त्रियां प्रावृट् स्त्रियां भूम्नि स्त्रियां प्रावृट् स्त्रियां भूम्नि स्त्रियां प्रावृट् स्त्रियां भूम्नि वर्षा अथ शरत् स्त्रियां वर्षा अथ शरत् स्त्रियां शरत् स्त्रियां शरत् स्त्रियां वर्षा अथ शरत् स्त्रियां वर्षा अथ शरत् स्त्रियां स्त्रियां प्रावृट् स्त्रियां भूम्नि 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 वर्षा अथ शरत् स्त्रियां शरत् स्त्रियां शरत् स्त्रियां षडमीरितवः पुंसि षड्मीरितवः पुंसि मार्गादीनां युगैः क्रमात् मार्गादीनां युगैः क्रमात् षडमीरितवः पुंसि षड्मीरितवः पुंसि मार्गादीनां युगैः क्रमात् मार्गादीनां युगैः क्रमात् षडमीरितवः पुंसि षड्मीरितवः पुंसि मार्गादीनां युगैः क्रमात् मार्गादीनां युगैः क्रमात् षडमीरितवः पुंसि मार्गादीनां युगैः क्रमात् षड्मीरितवः पुंसि मार्गादीनां युगैः क्रमात् संवत्सरो वत्सरोब्दो संवत्सरो वत्सरोब्दो संवत्सरो वत्सरोब्दो संवत्सरो वत्सरोब्दो हायनो स्त्री शरत्समा हायनो स्त्री शरत्समा संवत्सरो वत्सरोब्दो हायनो स्त्री शरत्समाः संवत्सरो वत्सरोब्दो हायनो स्त्री शरत्समा मासेन स्यादहोरात्रः मासेन स्यादहोरात्रः मासेन स्यादहोरात्रः मासेन स्यादहोरात्रः पैत्रो वर्षेण दैवतः पैत्रो वर्षेण दैवतः मासेन स्यादहोरात्रः पैत्रो वर्षेण दैवतः मासेन स्यादहोरात्रः पैत्रो वर्षेण दैवतः दैवे युगसहस्रे द्वे दैवे युगसहस्रे द्वे दैवे युगसहस्रे द्वे दैवे युगसहस्रे द्वे ब्राह्मः कल्पौतु तौ नृणाम् ब्रह्मा कल्पौतु तौ नृणाम् ब्राह्मः कल्पौतु तौ नृणाम् ब्रह्मः कल्पौतु तौ नृणाम् कल्पौतु तौ नृणाम् कल्पौतु तौ नृणाम् दैवे युगसहस्रे द्वे ब्राह्मः कल्पौतु तौ नृणाम् दैवे युगसहस्रे द्वे ब्रह्मः कल्पौतु तौ नृणाम् ब्राह्मः कल्पौतु तौ नृणाम् ब्रह्मः कल्पौतु तौ नृणाम् दैवे युगसहस्रे द्वे ब्राह्मः कल्पौतु तौ नृणाम् दैवे युगसहस्रे द्वे ब्रह्मः कल्पौतु तौ नृणाम् मन्वन्तरं तु दिव्यानां मन्वन्तरं तु दिव्यानां युगानामेकसप्ततिः युगानामेकसप्ततिः मन्वन्तरं तु दिव्यानां युगानामेकसप्ततिः मन्वन्तरं तु दिव्यानां युगानामेकसप्ततिः संवर्तः प्रलयः कल्पः संवर्तः प्रलयः कल्पः क्षयः कल्पान्त इत्यपि क्षयः कल्पान्त इत्यपि संवर्तः प्रलयः कल्पः क्षयः कल्पान्त इत्यपि संवर्तः प्रलयः कल्पः क्षयः कल्पान्त इत्यपि अस्त्री पंकं पुमान् पाप्मा अस्त्री पंकं पुमान् पाप्मा अस्त्री पंकं पुमान् पाप्मा अस्त्री पंकं पुमान् पाप्मा पापं किल विषकल्मषम् पापं किल विषकल्मषम् अस्त्री पंकं पुमान् पाप्मा पापं किल विषकल्मषम् अस्त्री पंकं पुमान् पाप्मा पापं किल विषकल्मषम् कलुषं वृजिनैनोघ कलुषं वृजिनैनोघ कलुषं वृजिनैनोघ कलुषं वृजिनैनोघ महो दुरितदुष्कृतं महो दुरितदुष्कृतम् महो दुरितदुष्कृतं महो दुरितदुष्कृतम्
कलुषं वृजिनैनोघ मंहो दुरितदुष्कृतं खलु संवृजनैनोगमो दुरितदुष्कृतम् स्याद्धर्ममस्त्रियां पुण्य स्याद्धर्ममस्त्रियां पुण्य स्याद्धर्ममस्त्रियां पुण्य स्याद्धर्ममस्त्रियां पुण्य श्रेयसी सुकृतं वृषः श्रेयसी सुकृतं वृषः स्याद्धर्ममस्त्रियां पुण्य श्रेयसी सुकृतं वृषः स्याद्धर्ममस्त्रियां पुण्य श्रेयसी सुकृतं वृषः मुत्प्रीतिः प्रमदो हर्षः मुत्प्रीतिः प्रमदो हर्षः मुत्प्रीतिः प्रमदो हर्षः मुत्प्रीतिः प्रमदो हर्षः प्रमोदामोदसम्मदाः प्रमोदामोदसन्मदाः मुत्प्रीतिः प्रमदो हर्षः प्रमोदामोदसम्मदाः मुत्प्रीतिः प्रमदो हर्षः प्रमोदामोदसन्मदाः स्यादानन्दथुरानन्दः स्यादानन्दतुरानन्दः स्यादानन्दथुरानन्दः स्यादानन्दतुरानन्दः सर्मसातसुखानि च सर्मसातसुखानि च स्यादानन्दथुरानन्दः सर्मसातसुखानि च स्यादानन्दतुरानन्दः सर्मसातसुखानि च स्यादानन्दथुरानन्दः सर्मसातसुखानि च स्यादानन्दतुरानन्दः सर्मसातसुखानि च स्वश्रेयसं शिवं भद्रं स्वश्रेयसं शिवं भद्रं स्वश्रेयसं शिवं भद्रं स्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभं कल्याणं मङ्गलं शुभं स्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभं स्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम् स्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभं स्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम् भावुकं भविकं भव्यं भावुकं भविकं भव्यं कुशलं क्षेममस्त्रियां कुशलं क्षेममस्त्रियां भावुकं भविकं भव्यं कुशलं क्षेममस्त्रियां भावुकं भविकं भव्यं कुशलं क्षेममस्त्रियां सस्तं चाथ त्रिषुद्रव्ये सस्तं चात त्रिसुद्रव्ये पापं पुण्यं सुखादि च पापं पुण्यं सुखादि च सस्तं चाथ त्रिषुद्रव्ये पापं पुण्यं सुखादि च सस्तं चात त्रिसुद्रव्ये पापं पुण्यं सुखादि च पापं पुण्यं सुखादि च पापं पुण्यं सुखादि च सस्तं चाथ त्रिषुद्रव्ये पापं पुण्यं सुखादि च सस्तं चात त्रिसुद्रव्ये पापं पुण्यं सुखादि च मतल्लिका मचर्चिका प्रकाण्डमुद्धतल्लजौ मतल्लिका मचर्चिका प्रकाण्डमुद्धतल्लजौ मतल्लिका मचर्चिका प्रकाण्डमुद्धतल्लजौ मतल्लिका मचर्चिका प्रकाण्डमुद्धतल्लजौ प्रशस्तवाचकान्यमुन्ययः सुभावहो विधिः प्रशस्तवाचकान्यमुन्ययः सुभावहो विधिः प्रशस्तवाचकान्यमुन्ययः सुभावहो विधिः प्रशस्तवाचकान्यमुन्ययः सुभावहो विधिः दैवं दिष्टं भागधेयं दैवं दिष्टं भागधेयं दैवं दिष्टं भागधेयं दैवं दिष्टं भागधेयं भाग्यम स्त्री नियतिर्विधिः। भाग्यं स्त्रीनियतिर्विधिः। ये सब भाग्य के वाचक शब्द हैं। दैवं दिष्टं भागधेयं भाग्यम स्त्री नियतिर्विधिः। दैवं दिष्टं भागधेयं भाग्यं स्त्रीनियतिर्विधिः। हेतुर्ना कारणं बीजं हेतुर्ना कारणं बीजं हेतुर्ना कारणं बीजं हेतुर्ना कारणं बीजं निदानं त्वादिकारणं निदानं त्वादिकारणं निदानं त्वादिकारणं निदानं त्वादिकारणं हेतुर्ना कारणं बीजं निदानं त्वादिकारणं हेतुर्ना कारणं बीजं निदानं त्वादिकारणं क्षेत्रज्ञ आत्मा पुरुषः क्षेत्रज्ञ आत्मा पुरुषः क्षेत्रज्ञ आत्मा पुरुषः क्षेत्रज्ञ आत्मा पुरुषः प्रधानं प्रकृतिः स्त्रियां प्रधानं प्रकृतिः स्त्रियां क्षेत्रज्ञ आत्मा पुरुषः प्रधानं प्रकृतिः स्त्रियां क्षेत्रज्ञ आत्मा पुरुषः प्रधानं प्रकृतिः स्त्रियां विशेषः कालिकोऽवस्था विशेषः कालिकोऽवस्था
गुणाः सत्त्वं रजस्तमः गुणाः सत्त्वं रजस्तमः गुणाः सत्त्वं रजस्तमः गुणाः सत्त्वं रजस्तमः विशेषः कालिकोऽवस्था गुणा विशेषः कालिकोऽवस्था विशेषः कालिकोऽवस्था विशेषः कालिकोऽवस्था गुणाः सत्त्वं रजस्तमः गुणाः सत्त्वं रजस्तमः विशेषः कालिकोऽवस्था गुणाः सत्त्वं रजस्तमः विशेषः कालिकोऽवस्था गुणाः सत्त्वं रजस्तमः जनुर्जनन जन्मानि जनुर्जनन जन्मानि जनुर्जनन जन्मानि जनुर्जनन जन्मानि जनुर्जनन जन्मानि जनुर्जनन जन्मानि जनिरुत्पत्तिरुद्भवः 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 जनुर्जनन जन्मानि जनिरुत्पत्तिरुद्भवः जनुर्जनन जन्मानि जनिरुत्पत्तिरुद्भवः प्राणी तु चेतनो जन्मी प्राणी तु चेतनो जन्मी प्राणी तु चेतनो जन्मी प्राणी तु चेतनो जन्मी जन्तुजन्युशरीरिणः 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 प्राणी तु चेतनो जन्मी जन्तुजन्युशरीरिणः प्राणी तु चेतनो जन्मी जन्तुजन्युशरीरिणः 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 प्राणी तु चेतनो जन्मी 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 जन्तुजन्युशरीरिणः जातिर्जातं च सामान्यं जातिर्जातं च सामान्यं जातिर्जातं च सामान्यं जातिर्जातं च सामान्यं व्यक्तिस्तु पृथगात्मता व्यक्तिस्तु पृथगात्मता व्यक्तिस्तु पृथगात्मता व्यक्तिस्तु पृथगात्मता जातिर्जातं च सामान्यं व्यक्तिस्तु पृथगात्मता जातिर्जातं च सामान्यं व्यक्तिस्तु पृथगात्मता चित्तं तु चेतो हृदयं चित्तं तु चेतो हृदयं चित्तं तु चेतो हृदयं चित्तं तु चेतो हृदयं स्वान्तं हृन्मानसं मनः स्वान्तं हृन्मानसं मनः स्वान्तं हृन्मानसं मनः स्वान्तं हृन्मानसं मनः चित्तं तु चेतो हृदयं स्वान्तं हृन्मानसं मनः चित्तं तु चेतो हृदयं स्वान्तं हृन्मानसं मनः इति कालवर्गः। इति कालवर्गः। अब आगे धी वर्ग का उच्चारण कराएंगे। सभी को हरि ओम नमो नमः।